नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। इदानीं यतो वाचो निवर्तन्ते इत्यादिकम् उक्तम्। अनन्तरं तस्माद्वा एतस्माद् इत्यादि पूर्ववत् अन्योन्तरात्मा विज्ञानमयः। इदानीं चतुर्थः अनुवाकः आरब्धः अस्ति। तत्र यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचन इति जातम्। तस्यैष एव शारीरात्मा यः पूर्वस्य तस्माद्वा एतस्मान् मनोमयात् अन्योन्तर आत्मा विज्ञानमयः। यतो वाचो निवर्तन्ते यतः यस्मात् इत्यर्थः एकरसाद् आनन्दात् आनन्दरूपाद् आत्मनः तत्र मनसा सह वाचामपि अप्राप्तिः उच्यते। नाम ते निवर्तन्ते इत्यर्थः। तादृश ब्रह्मणः स्वरूपभूत आनन्दम् एव मनोमयस्य शिरःपक्षादिरूपं यः विद्वान् तत्र उपासते तस्य कदापि भीतिः न भवति इत्युक्तम्। इतः परं यः पूर्वस्य तस्यैव शारीरः आत्मा कः इति चेत् तस्माद्वा एतस्मान् मनोमयात् अन्योन्तरः आत्मा विज्ञानमयः। विज्ञानमयः पूर्वस्य मनोमयस्य आत्मा वर्तते। तेनैष पूर्णः तेन एषः पूर्णो वर्तते। स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः इत्येतावत्पर्यन्तम् उक्तव्याख्यानम् इत्यर्थः। तदेव उच्यते तत्र तस्य पूर्वस्य प्राणमयस्य एषः एव आत्मा शारीरः। शरीरे प्राणमये भवः शारीरः। शरीरम् अत्र इदानीं विज्ञानमयस्य शरीरं प्राणमयः प्राणमयस्य आत्मा विज्ञानमयः। तथा च एकस्य शरीरत्वं जातम् अपरस्य आत्मत्वं जातम्। कः इति चेत् य एष मनोमयः। तर्हि नाम इदानीं तत्पूर्वतनमनोमयस्यापि उच्यते यस्य तस्य पूर्वस्य प्राणमयस्य एषः आत्मा। प्राणमयस्य आत्मा मनोमयः। तर्हि इदानीं मनोमयस्य आत्मत्वे प्राणमयस्य शरीरत्वं तथा च शरीरे प्राणमये भवः शारीरः। तर्हि प्राणमयस्य शारीरः अयं यः इदानीं मनोमयः वर्तते सः प्राणमयस्यापि आत्मा शारीरः। कः इति चेत् य एष मनोमयः। तस्माद्वा एतस्माद् इत्यादि पूर्ववत्। अर्थात् यदा एकः कोशः उच्यते तदानीम् अस्य कोशस्य प्राग् विद्यमानः यः कोशः तस्य कोशस्य अयं कोशः आत्मा भवति। अनन्तरम् अयं च कोशः वस्तुतः आत्मा न इति अनन्तरम् उच्यते। कुतः? यतः अस्यापि कश्चन आत्मा वर्तते। तर्हि एवं रूपेण यत्र परम्परा समाप्यते तत्र वस्तुतः
आत्मा अस्ति इत्यर्थः तस्य आत्मत्वं भवति इति इदानीं क्रमः तर्हि प्रथमं किं क्रियते तस्य कोशस्य विवरणं कृत्वा कोशस्य अङ्गादिकम् उक्त्वा ततः परं सः यः कोशः वर्तते ततोपि अपेक्षया अन्यः कोशः वर्तते इत्युक्त्वा तस्य कोशस्य इदं शरीरं भवति अतः अस्य कोशस्य आत्मा अग्रिमः कोशः इति पूर्वपूर्वतनकोशापेक्षया उत्तरोत्तरकोशानाम् आत्मत्वम् इत्यर्थः तथा च अत्र तस्माद्वा एतस्मादित्यादि पूर्ववत् तत्र उक्तव्याख्यानम् इति कृत्वा अतिरोहितार्थमिति कृत्वा पुनः नोक्तम् अन्योन्तरात्मा विज्ञानम् इदानीं किमुच्यते प्राणमयस्य आत्मरूपत्वेन विद्यमानः यः मनोमयः सोऽपि वस्तुतः तत्र आत्मा भवितुं नार्हति तस्यापि अन्तः कश्चन अन्तरः आत्मा विज्ञानमयाख्यः वर्तते तथा च मनोमयस्य आभ्यन्तरः विज्ञानमयः मनोमयः वेदात्मा उक्तः अन्योन्तरात्मा विज्ञानम् इत्यस्य अर्थः मनोमयस्य आभ्यन्तरः मनोमयस्य अपेक्षयापि अन्तः विद्यमानः कः विज्ञानमयः तस्य नाम विज्ञानमयः इति पूर्वं तु मनोमयः वेदात्मा उक्तः मनोमय इति शब्देन कः तत्र उक्तः इति चेत् वेदात्मा उक्तः अर्थात् मनोमयः वेदात्मा इत्युक्ते वेदरूपः इत्युक्तम् अतः वेदस्य मनोमयत्वम् उक्तम् अत एव मनोमयः वेदात्मा तथा च वेदात्मनि मनोमये उक्ते सति वेदार्थस्य बुद्धिस्तत्त्वात् विज्ञानमयः इत्यत्र वेदार्थज्ञानमेव प्रकृत्यर्थम् इत्याशयेन आह तथा च किम् इदानीं वेदात्मा उक्तः मनोमयकोश सन्दर्भे तदानीम् इतः परं किं वक्तव्यं तर्हि वेदार्थविषया बुद्धिः निश्चयात्मिका विज्ञानं तच्च अध्यवसायलक्षणम् अन्तःकरणस्य धर्मः मनोमयस्यापि कश्चन आभ्यन्तरः आत्मा वर्तते तस्य नाम विज्ञानमयः इति विज्ञानमयः नाम कः इति वक्तव्यं तदुच्यते वेदार्थविषया बुद्धिः निश्चयात्मिका विज्ञानं विज्ञानं नाम पूर्वं तु वेदात्मा उक्तः मनोमयशब्देन इदानीं वेदार्थविषया बुद्धिः अर्थात् वेदस्य अर्थः कश्चन अस्ति खलु वेदवाक्यानाम् अर्थः तादृशः अर्थः निर्णेतव्यः खलु तर्हि निर्णीतः यः अर्थः अर्थात् निश्चयात्मकवृत्तिः वेदार्थविषया बुद्धिः नाम वेदविषयिणी बुद्धिः सा किं रूपा किमात्मिका निश्चयात्मिका तथा च बुद्धेः इदं लक्षणं भवति निश्चयात्मिका बुद्धिः संशयात्मकं मनः एवं खलु अभिमानो अहङ्कारः इत्येवं रूपेण अन्तःकरणानां लक्षणं भवति तत्र निश्चयात्मकत्वम् अथवा निश्चय इति कार्यं भवति बुद्धेः तर्हि किं विषयकनिश्चयः वेदार्थविषयकनिश्चयः अतः वेदार्थविषया बुद्धिः निश्चयात्मिका विज्ञानं तदेव विज्ञानमित्युच्यते तच्च अध्यवसायलक्षणं तदेव अध्यवसायो नाम बुद्धिः अध्यवसायो बुद्धिः धर्मो ज्ञानं विराग ऐश्वर्यम् इति सांख्यकारिकायाम् उक्तम् तथा च अध्यवसायो नाम निश्चयः इत्यर्थः तदेव अन्तःकरणस्य धर्मः इत्युक्तम् कुतः धर्मः इत्युच्यते अत्र पूर्वं वेदस्य मनोमयत्वं यदा उक्तं तदानीं तेषां वेदानां मनोवृत्तिरूपत्वमात्रं नोक्तम् अपि तु आत्मरूपत्वमपि उक्तं कुतः वृत्त्यवच्छिन्नचैतन्यं गृह्यते इत्युक्तमासीत् अतः वृत्त्यवच्छिन्नचैतन्यपर्यन्तम् अनुधावनं कर्तव्यमस्ति तर्हि मनोमयः इत्युक्ते वेदात्मा इत्युक्ते तादृश मनोवृत्ति अवच्छिन्नचैतन्यम् इति उक्तं तर्हि इदानीं मनोमयस्य चैतन्य नाम तादृश अवच्छिन्नचैतन्यत्वम् इति उच्यते तर्हि विज्ञानमयस्यापि आत्मत्वं वक्तव्यं खलु इति प्रश्नः अथवा शङ्का आगता अतः विज्ञानमपि चैतन्यमेव खलु भवति अतः विज्ञानमयोऽपि वेदात्मा इति कृत्वा उभयोरपि एकत्वम् आगतं खलु इति प्रश्नः तदानीमुच्यते धर्मः इति अन्तःकरणस्य धर्मः इत्युक्तम् अन्तःकरणस्य धर्मः धर्मो नाम
अत्र विज्ञानम् इत्यत्र ज्ञाधातुरस्ति। ज्ञाधातोः प्रकृत्यर्थः ज्ञानं भवति। तथा च विज्ञानं तज्ज्ञानं कीदृशम् इति चेत् अन्तःकरणस्य धर्मरूपम्। अतः अन्तःकरणस्य धर्मः तस्य चैतन्य नाम तच्चैतन्यं न इत्यर्थः। चेतनरूपत्वं नास्ति, अन्तःकरणस्य धर्मः सः इति कृत्वा न चैतन्यम् इति विशेषेण वक्तुं धर्मः इत्युक्तम्। तन्मयः निश्चयविज्ञानैः प्रमाणस्वरूपैः निर्वर्तितः आत्मा विज्ञानमयः। तर्हि विज्ञानं नाम किम् इति प्रथमम् उक्तं, ततः परं विज्ञानमयः कः इत्युक्तम्। तर्हि विज्ञानं नाम किम्? वेदार्थविषयिणी बुद्धिः विज्ञानम् अथवा निश्चयात्मिका बुद्धिः विज्ञानम् इत्युच्यते। विज्ञानं तच्च अध्यवसायलक्षणम् इत्युक्तम्। तस्य लक्षणं किम्? अध्यवसायो बुद्धिः इति लक्षणं तस्य। अन्तःकरणस्य धर्मः सः न चैतन्यरूपः अपितु अन्तःकरणधर्मरूपः। तन्मयः तादृशविज्ञानमयः इत्यर्थः। तादृशविज्ञानमय इत्यस्य अर्थः निश्चयविज्ञानैः प्रमाणस्वरूपैः निर्वर्तितः आत्मा विज्ञानमयः इति विज्ञानमयस्य विवरणमिदम्। तथा च विज्ञानमयः इत्युक्ते निश्चयविज्ञानैः प्रमाणस्वरूपैः निर्वर्तितः इत्युक्तम्। निश्चयवृत्त्यवस्थम् अन्तःकरणमेव अत्र विज्ञानमयः इत्युच्यते। वस्तुतः मनोमयः विज्ञानमयः इत्युक्ते मनसः बुद्धेश्च को भेदः इति चेत् वृत्तिभेदात् भेदः इत्युच्यते। अन्तःकरणमेव उभयमपि, वृत्तिभेदात् भेदः इति अस्माकं मतम्। तथा च अत्र यदा निश्चयात्मिका वृत्तिः भवति वृत्तिमदन्तःकरणं बुद्धिरित्युच्यते। संशयात्मकवृत्तिमदन्तःकरणं मनः इत्युच्यते। तथा च अत्र निश्चयवृत्त्यवस्थम् अन्तःकरणमेव अत्र विज्ञानमयः इति अवस्थाभेदेन अत्र उक्तमस्ति। तथा च निश्चयविज्ञानैः प्रमाणस्वरूपैः निर्वर्तितः आत्मा विज्ञानमयः नाम प्रमारूपैः विज्ञानैः। विज्ञानं नाम प्रमारूपं भवति, अनधिगत अबाधितार्थविषयकप्रमा। तादृश प्रमारूपैः विज्ञानैः विशेषणभूतैः तद्विशिष्टतया निर्वर्तितः निष्पादितः अन्तःकरणात्मा धर्मी। नाम अन्तःकरणमेव धर्मी अत्र उच्यते इत्यर्थः। विज्ञानमयशब्दवाच्यताम् आपन्नः अर्थात् तादृश अन्तःकरणं निश्चयात्मकवृत्तिमदन्तःकरणम् एव अत्र विज्ञानमयशब्दवाच्यं भवति। तथा च तादृशशब्दवाच्यं भूत्वा मनोमयस्य आत्मा भवति इत्यर्थः। तदेव उक्तं निश्चयविज्ञानैः प्रमाणस्वरूपैः निर्वर्तितः आत्मा विज्ञानमयः। प्रमाणविज्ञानपूर्वको हि यज्ञादिस्तायते। प्रमाणविज्ञानपूर्वकः इत्युक्ते प्रमाणेन जायते। अत्र प्रमात्मक अन्तःकरणवृत्तिः स्वीकृता बुद्धिरिति, निश्चयात्मिका अन्तःकरणवृत्तिरिति। तथा च तादृश प्रमात्मिका वृत्तिः केन जायते? प्रमाणेन जायते। अतः प्रमाणविज्ञानपूर्वकः। तथा च प्रमाणेन जायमानं यद्विज्ञानं तत्पूर्वकः एव यज्ञादिः तायते। यज्ञादयः क्रियन्ते इत्यर्थः। तायते इत्युक्ते तनुविस्तारे इति धातुः विस्तारः इत्यर्थः। तायते इत्युक्ते विस्तार्यते इत्यर्थः। तायते नाम विस्तार्यते। विस्तार्यते नाम कोऽर्थः? अनुष्ठीयते इत्यर्थः। यज्ञादिकं सर्वम् अनुष्ठीयते। केन? तत्र पूर्वमपि उक्तं कर्मसु कः अधिकारी इति चेत् तत्र अर्थी समर्थो विद्वान् यजेत इत्युक्तत्वात् तत्र तस्य विद्वत्तापि अपेक्षिता। अर्थात् अर्थी समर्थो विद्वान्। विद्वान् शब्देन यज्ञः कथं करणीयः, तत्र कः विधिः, किमङ्गं किमङ्गी इति अङ्गाङ्गिभावादिकं ज्ञातव्यमस्ति। तस्य फलं ज्ञातव्यमस्ति, भावना ज्ञातव्या वर्तते। किं कर्तव्यं, केन कर्तव्यं, कथं कर्तव्यम् इत्यादि भावना भवन्ति, तत्सर्वं ज्ञातव्यं भवति। तर्हि तादृशविज्ञानसहिततया एव यज्ञादयः तायन्ते अथवा क्रियन्ते, विस्तार्यन्ते, अनुष्ठीयन्ते इत्यर्थः।
अतः किं प्रमाणविज्ञानपूर्वको हि यज्ञादिस्तायते अर्थात् एतादृश प्रमात्मकविज्ञानेनैव निश्चयात्मकविज्ञानेनैव यज्ञादयः अनुष्ठीयन्ते इत्यर्थः। अस्तु तेन किम् इति चेत् यज्ञादिहेतुत्वं च वक्ष्यति श्लोकेन तथा च विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च इति अग्रे अस्ति। अतः यज्ञादीनां हेतुः विज्ञानम् इति अग्रे वक्ष्यते मन्त्रेण। अतः यज्ञानुष्ठानहेतु वेदार्थज्ञानमेव अत्र विज्ञानमयशब्देन उच्यते। अर्थात् यज्ञादिकम् अनुष्ठातुं वेदवाक्यानां निश्चयात्मकम् अर्थः कः इति निश्चयात्मकज्ञानं यदपेक्षते तदेव वेदार्थज्ञानम् इत्युच्यते। तादृशवेदार्थज्ञानमेव अत्र विज्ञानमयशब्दवाच्यं भवति। यज्ञादिहेतुत्वं च वक्ष्यति श्लोकेन। निश्चयविज्ञानवतो हि कर्तव्येषु अर्थेषु पूर्वं या श्रद्धा उत्पद्यते सा सर्वकर्तव्यानां प्राथम्यात् शिर इव शिरः। इदानीं मनोमयस्य पूर्वस्य विज्ञानमयस्य आत्मत्वम् उक्त्वा तादृशविज्ञानमयस्य इदानीम् अवयवादिकल्पना क्रियते। कथं कृतमस्ति अत्र? तस्य श्रद्धैव शिरः, ऋतं दक्षिणः पक्षः, सत्यमुत्तरः पक्षः, योग आत्मा, महः पुच्छं प्रतिष्ठा, तदप्येष श्लोको भवति। तस्य श्रद्धैव शिरः, अस्य विज्ञानमयस्य शिरः किं? श्रद्धा। दक्षिणः पक्षः भवति ऋतम्, उत्तरः पक्षः भवति सत्यम्, अनन्तरम् आत्मा भवति योगः। योगः नाम समाधि। महः पुच्छं प्रतिष्ठा, महत्तत्त्वं यद्वर्तते तदेव पुच्छमिव पुच्छमस्ति, प्रतिष्ठा वर्तते, आधारः वर्तते इत्यस्मिन् अर्थे अयं श्लोको वर्तते इति मन्त्रः। तस्य विवरणं क्रियते। तत्र तस्य श्रद्धैव शिरः इत्युक्तं। विज्ञानमयस्य शिरः किं? श्रद्धा। कुतः श्रद्धा नाम का भवति? कुतः श्रद्धा प्रधाना भवति इति उच्यते। निश्चयविज्ञानवतो हि कर्तव्येषु अर्थेषु पूर्वं या श्रद्धा उत्पद्यते सा सर्वकर्तव्यानां प्राथम्यात् शिरः इति। तत्र श्रद्धा अपेक्षिता भवति। सर्वत्रापि कर्मणि एव इति न, ज्ञानेपि श्रद्धा अपेक्षिता भवति। तत्र साधनचतुष्टयसम्पत्तावपि श्रद्धायाः तत्र प्राधान्यमस्ति। तत्र शमदम उपरति तितिक्षा समाधान श्रद्धा। तर्हि शमदमादिषु श्रद्धा अन्तर्भूता अस्ति। यदि श्रद्धा नास्ति मुमुक्षुत्वं न भवति, जिज्ञासा न भवति। एवमेव श्रद्धायाः अभावे कर्मानुष्ठानमपि न सम्भवति। अतः कर्मानुष्ठानार्थं श्रद्धा अपेक्षिता। तत्र भामतीकारैः प्रथमसूत्रस्य विवरणसन्दर्भे एकं वाक्यमुच्यते, विधिषु श्राद्धो अधिकारी न अश्राद्धः। विधिषु कः अधिक्रियते नाम इदानीं तत्र ज्योतिष्टोमेन स्वर्गकामो यजेत इति विधिवाक्यम्। एतादृशकर्मानुष्ठानकरणेन स्वर्गरूपफलं प्राप्यते इति तस्य आशयः। तर्हि इदानीम् अत्र कः अधिकारी भवति? केन अयं यागः कर्तुं शक्यः इति चेत् यस्य तत्र वेदे प्रामाण्यबुद्धिः प्रथमं भवेत्। यदि वेदे प्रामाण्यबुद्धिर्नास्ति तदानीं तद्वाक्यस्य अर्थः अवगम्यते चेदपि तस्य तत्र प्रवृत्तिः न भवति। तर्हि किं जातं? वेदे प्रामाण्यबुद्धिः इति एकं, द्वितीयं तावत् आत्मा शरीरातिरिक्तः कश्चन आत्मा वर्तते इत्यपि बुद्धिः स्यात्। अन्यथा तत्र ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यं शृण्वन्नपि सः कदाचित् तस्य शरीरमेव आत्मा इति यदि सः चिन्तयति तदेव अस्य शरीरस्य दाहानन्तरम् आत्मनः अस्तित्वमेव न भवति इति कृत्वा स्वर्गादिकमेव न भवति, अतः मरणानन्तरं तादृशस्वर्गादिफलं न प्राप्यते इति तस्य ज्ञानं स्यात्। तस्सः अपि अत्र नाधिक्रियते। तर्हि कः अधिक्रियते इति चेत् आस्तिकः स्यादिति एकम्। आस्तिकश्चेदपि नाम आस्तिकः नाम आस्तिकत्वं कुत्र वेदप्रामाण्य अभ्युपगन्ता सः स्यात् तदपि आस्तिकत्वमेव।
न केवलं तत् देहादिव्यतिरिक्ततया आत्मनः अस्तित्वं तेन स्वीकर्तव्यं स्यात् स्वीकर्तव्यं भवति इति द्वितीयं। तृतीयं तावत् एतद्द्वयमपि अस्ति चेदपि कदाचित् तस्य इच्छा नास्ति चेत् तस्य नाम एतादृशफलं सम्भवति इति यदि विश्वासः नास्ति चेदपि पुनः तस्य प्रवृत्तिः न भवति। अतः वेदवाक्यं प्रमाणभूतत्वादेव अग्निष्टोमादि यागेषु यागविषयकविधीनाम् अर्थवत्वं वर्तते। अर्थवत्वमस्ति, अत एव अग्निष्टोमादि ज्योतिष्टोमादि यागकरणेन तत् फलं यदुक्तं तत् फलं प्राप्यते इति यस्य श्रद्धा वर्तते सः तदनुतिष्ठति। तथा च श्रद्धा इत्युक्ते प्रामाणिकी बुद्धिः, प्रामाणिकत्वं तस्य स्यात्। इतोपि श्रद्धा कथम् अपेक्षिता इति चेत् नाम यस्य यागस्य नाम कर्मणः विषये इदानीं चिन्त्यमानमस्ति, तर्हि कर्मणि श्रद्धा अपेक्षिता भवति। यदि श्रद्धा नास्ति तदानीं तस्य अधिकारः तस्य न भवति, तादृशः पुरुषः नाधिक्रियते इत्युक्तम्। वेदेन यानि यानि अङ्गानि समग्राणि अनुष्ठेयत्वेन उक्तानि तेषाम् अनुष्ठानं तेन कर्तव्यं भवति। तत्र विश्वासः अपेक्षितो भवति। अतः विधिषु श्राद्धः अधिकारी न अश्राद्धः इत्युक्तम्। तदेव अत्र उच्यते निश्चयविज्ञानवतो हि कर्तव्येषु अर्थेषु कर्तव्यः अर्थः कः भवति? एकैकस्य वर्णस्य इदं कर्तव्यम् इति वेदेनैव विधीयते। तर्हि वेदेन ज्ञायमान कर्तव्यविशेषेषु अर्थेषु पूर्वं या श्रद्धा उत्पद्यते, अर्थात् श्रद्धा पुरस्सरमेव सः कर्माणि अनुतिष्ठति। तर्हि कर्मणाम् अनुष्ठानात् प्रागेव श्रद्धारूपद्रव्यम् अपेक्षते। यदि श्रद्धा नास्ति तर्हि तस्य तत्र प्रवृत्तिः न भवति। अतः इदानीम् एकश्चन कर्मसु प्रवृत्तः इत्युक्ते ततः प्रागेव नाम कर्मसु प्रवृत्तिः या जायते तादृशप्रवृत्तेः प्राक्षणे एव तस्य मनसि श्रद्धा स्यात्। निश्चयविज्ञानवतो हि कर्तव्येषु अर्थेषु पूर्वं या श्रद्धा उत्पद्यते इत्युक्ते निश्चयविज्ञानेन ततः प्राक् किमपेक्षते? श्रद्धापि अपेक्षिता, ततः परं कर्मानुष्ठानं। सा सर्वकर्तव्यानां प्राथम्यात् शिर इव शिरः इत्युक्ते निश्चयविज्ञानमस्ति, अनन्तरं श्रद्धा उत्पन्ना अतः कर्माणि अनुतिष्ठति। तथा च सर्वकर्तव्यानां प्राथम्यात् कर्तव्यानां प्राक् श्रद्धा अपेक्षा नियतपूर्ववृत्तित्वं तस्य वर्तते। यदि श्रद्धा नास्ति तर्हि स तत्र नाधिकृतो भवति। अतः तस्य अधिकारसम्पादिका एव भवति श्रद्धा। अतः सर्वेषामपि कर्तव्यानाम् अपेक्षया प्रथमं श्रद्धा अपेक्षिता इति कृत्वा तस्य कर्तव्यानां प्राथम्यात् शिर इव शिरः प्रधानभूता सा इत्यर्थः। अतः शिरस्त्वेन कल्पितं, नाम शिरः यथा प्रधानं भवति अङ्गेषु तद्वत् श्रद्धापि विज्ञानमयस्य शिरः वर्तते। ऋतसत्ये यथा व्याख्याते एव। ततः परं दक्षिणः पक्षः उक्तः, उत्तरः पक्षः उक्तः। ऋतं दक्षिणः पक्षः, सत्यमुत्तरः पक्षः इति। तर्हि विज्ञानमयस्य दक्षिणः पक्षः कः? ऋतम्। उत्तरपक्षः सत्यम्। ऋतसत्ययोः विवरणं तु द्विवारं तत्र शिक्षावल्यामेव कृतमस्ति, पूर्वस्यां वल्यां कृतमस्ति। तादृशस्वरूपतः ऋतं सत्यञ्च यथा व्याख्याते एव, पूर्वस्यां वल्यां यथा व्याख्यातं तद्वदेव अत्र गृहीतव्यं, तदेव अत्र गृहीतव्यम् इत्यर्थः। ऋतसत्ये यथा व्याख्याते एव। तत्र ऋतसत्ययोः सामान्यतः सरलतया किं वक्तुं शक्यते इति चेत् तस्य शास्त्राचार्य उपदेशेन वा कथञ्चित् यस्य वस्तुनः तत्त्वं यथा ज्ञातं यथा अस्ति तथैव ज्ञातं तादृशं ज्ञानरूपमेव तस्य ऋतत्वम् उच्यते, ऋतम् इत्युच्यते। तदेव यदा शब्दादिभिः प्रकाश्यते तदानीं सत्यम् इत्युच्यते। तस्य व्याख्यानमपि पूर्ववल्लिषु कृतमस्ति। तथा च ऋतसत्ये यथा व्याख्याते एव। अग्रे किमस्ति? योग आत्मा इत्यस्ति। अस्य विज्ञानमयस्य मध्यस्थानीयः कः, आत्मा कः इति चेत् योगः। योगो नाम अत्र युजसमाधौ इति धातु एव स्वीकर्तव्यः।
तथा च युजिर्योगे युजसमाधौ इति धातुद्वयमस्ति। तत्र युजसमाधौ इति धातुः स्वीकर्तव्यः। तथा च अत्र समाधिः इत्युक्ते नाम समाधानम् इत्यस्ति। योगः युक्तिः समाधानम् इत्युक्तं। योगो नाम समाधिः, समाधिर्नाम समाधानं, समाधानं नाम सम्यक् आधानं, सम्यक् संस्थापनम् इत्युक्ते चित्तवृत्तीनां निरोधः इत्यभिधायते। तथा च समाधि एकस्मिन् विषये एव सम्यक् चित्तस्य स्थापनं यदि क्रियते तदेव समाधानम् इत्युच्यते। तादृशयुक्तिः समाधानम् इत्युक्तम्। तत् समाधानं तादृशयोगः एव अत्र समाधानशब्देन कथितो वर्तते। समाधानं समाधिः स च आत्मा मध्यकायः। कथं सः मध्यकायः भवति विज्ञानमयस्य? आत्मा इव आत्मा इति उक्तमग्रे। आत्मा इव आत्मा, यथा आत्मा इत्युक्ते प्रसिद्ध देहमध्यकाय इव इत्यर्थः। इत्युक्ते यथा अस्माकं देहस्य मध्यकायः भवति तद्वद् विज्ञानमयस्य अयं मध्यकायः इत्यर्थः। तथा समाधानस्य प्रसिद्धदेहमध्यकायस्य तत्र किं साध्यम् इति तत्र उच्यते। आत्मवतो हि युक्तस्य समाधानवतः अङ्गानि इव श्रद्धादीनि यथार्थप्रतिपत्तिक्षमाणि भवन्ति, तस्मात् समाधानं योगः आत्मा। तर्हि तस्य किं कार्यम् इति चेत् यथा तत्र आत्मा शब्देन किं कथ्यते अत्र पूर्वतन अन्नमयादिषु शरीरस्य मध्यभागस्य आत्मशब्द प्रयोगः कृतः। तथा च तस्य इदमेव शिरः, अयं दक्षिणः पक्षः, अयम् उत्तरः पक्षः, अयमात्मा इत्युक्तम्। अयमात्मा नाम देहस्य मध्यभागे एव आत्मा इत्युक्तमासीत्। तथा च तेषां तत्र सर्वत्रापि पर्यायेषु सर्वेष्वपि प्रसिद्धदेहस्य अङ्गानि शिर आदीनि स्वकार्यक्षमाणि भवन्ति इति तत्र प्रसिद्धम्। तथा च मुमुक्षोः युक्तस्य नाम समाहितचित्तस्य इत्यर्थः। योगः कस्य भवति? समाहितचित्तत्वमेव योगः। तादृशमुमुक्षोः युक्तस्य श्रद्धारुतसत्यानि यथार्थशब्दितब्रह्मप्रतिपत्तिरूपस्वकार्यक्षमाणि भवन्ति। कोऽर्थः? अङ्गरूपेण सर्वत्रापि कल्पना कृता वर्तते, शिर इत्यादि। तेषां किं कार्यं भवति? किं कार्यं भवति इत्युक्ते तत्र स्वस्वव्यापाराः केचन भवन्ति। इदानीं हस्तः, शिरः, तेषां किञ्चित् असाधारणं किञ्चित् कार्यं भवति। तथा च अत्र तावत् कस्य विज्ञानमयस्य आत्मरूपस्य योगस्य किं कार्यम् इति चेत् मुमुक्षुः यः वर्तते तस्य श्रद्धारुतसत्यानि सर्वाण्यपि नाम प्रतिपत्तिसाधनानि भवन्ति, कार्यक्षमाणि भवन्ति। अतः यथा देहावयवानां मध्ये मध्यकायः यथा सर्वेषामपि योजनं करोति, तद्वत् अयं योगः श्रद्धारुतसत्यानां सर्वेषामपि संयोगं सम्पादयति। तेन विज्ञानस्य यत् कार्यं तत् कार्यं कर्तुं शक्यते। नाम विज्ञानमयरूपस्य आत्मनः स्थितिः प्राप्यते। तथा च सर्वेषां संयोगः, आत्मा यथा मध्यदेहः सर्वेषाम् अवयवानां संयोगं करोति, तद्वदत्र शिर आदि नाम शिरादि नाम अत्र श्रद्धादि अवयवाः ये उक्ताः, तेषां सर्वेषामपि योगेन तत्र अस्य देहस्य अथवा विज्ञानमयस्य स्थितिं सम्पादयति इत्यर्थः। तथा च समाधेः प्राधान्यम्। समाधौ किं भवति? तत्र समाधौ मध्यकायदृष्टिः कर्तव्या इत्यर्थः। समाहितचित्तस्यैव श्रद्धादिकं सम्भवति, तेन अनुष्ठानादिकं सम्भवति इत्यर्थः। नाम मोक्षः सम्भवति समाधिद्वारैव। तदर्थं तस्य आत्मत्वम्। अत्र विज्ञानमयस्य मध्यभागत्वेन समाधिः चिन्तनीया इत्यर्थः। चिन्तनीयः अर्थात् समाधौ विज्ञानमयस्य आत्मत्वचिन्तनं कर्तव्यं। यतः उपासनं खलु, अतः उपासनायां तावत् आत्मत्वेन चिन्तनमेव अत्र उच्यते, वस्तुतः आत्मत्वं नोच्यते इत्यर्थः। आत्मवतो हि युक्तस्य समाधानवतः अङ्गानि इव श्रद्धादीनि यथार्थप्रतिपत्तिक्षमाणि भवन्ति। कोऽर्थः? यदि अत्र समाधानं समाधिरेव आत्मा, तादृश आत्मवतः अर्थात् समाधियुक्तस्यैव पुरुषस्य श्रद्धादीनि यथार्थप्रतिपत्तिक्षमाणि भवन्ति। श्रद्धादीनां यद्यद् वस्तुतः कर्तव्यं वर्तते तत् सर्वमपि कर्तुं सामर्थ्यं, क्षमत्वं
अत्र आयाति इत्यर्थः। तस्मात् समाधानं योगः आत्मा विज्ञानमयस्य। अतः विज्ञानमयस्य आत्मा कः? योगः अथवा समाधि। अनन्तरम् आधारः वक्तव्यः अस्य। उच्यते महः पुच्छं प्रतिष्ठा इति। महः इति महत्तत्त्वं प्रथमजम्। अत्र महः पुच्छं प्रतिष्ठा इत्यस्ति। महः नाम अत्र महत्तत्त्वम् इत्यर्थः। किं तन् महत्तत्त्वम् इत्युक्ते समष्ट्यन्तःकरण अभिमानी हिरण्यगर्भः। हिरण्यगर्भः अत्र उच्यते महत्तत्त्वशब्देन। महः इति शब्देन हिरण्यगर्भः उच्यते। सः कः? समष्ट्यन्तःकरणाभिमानी वर्तते। व्यष्ट्यन्तःकरणाभिमानी का भवति? तैजसः भवति। नाम अन्तःकरणं नाम अत्र सूक्ष्मशरीरम् इत्यर्थः। तर्हि समष्टिसूक्ष्मशरीराभिमानी हिरण्यगर्भः, व्यष्टिसूक्ष्मशरीराभिमानी तैजसः। अत्र समष्टिसूक्ष्मशरीराभिमानी उच्यते हिरण्यगर्भः। सः प्रथमजो वर्तते। प्रथमजो नाम कोऽर्थः? प्रथमजः नाम प्रथमं जातः। कथं प्रथमजत्वं तस्य इति चेत् विराडादीनाम् अपेक्षया प्रथमजत्वम् इति चिन्तनीयम्। विराडादीनाम् अपेक्षया हिरण्यगर्भः प्रथमोत्पन्नः, अतः तस्य प्रथमत्वं प्राथम्यम्, अतः महत्तत्त्वं प्रथमजम्। कुत्र उक्तं तथा? महद्यक्षं प्रथमजम् इति श्रुतावेव इदमुक्तमस्ति। हिरण्यगर्भः प्रथमजो वर्तते इति। तादृशः हिरण्यगर्भः अस्य विज्ञानमयस्य तत्र पुच्छं वर्तते इत्यर्थः। महः पुच्छं प्रतिष्ठा। इदानीं प्रश्नः, तस्य इदानीं कारणत्वं ज्ञायते एतेन। किमिति? प्रथमम् उत्पन्नत्वात् तस्य कारणत्वं ज्ञायते, अग्रिमान् प्रति कारणत्वं। किन्तु कारणत्वमस्ति इत्येतावता आधारः सः इति कथं ज्ञायते? किं व्याप्तिरस्ति वा? यद्यत् कारणं तत्तत् सर्वं प्रतिष्ठा इति। तर्हि प्रतिष्ठा नाम कोऽर्थः? आधार इत्यर्थः। तर्हि कारणत्वं भवद्भिरुच्यते प्रथमजत्वेन रूपेण। एतावता हिरण्यगर्भस्य विज्ञानमयस्य आधारत्वं कथं सम्भवति? आधारत्वं कथं? तदेव पृच्छ्यते। तदानीम् उच्यते पुच्छं प्रतिष्ठा कारणत्वात्। पुच्छमिति कुतः उच्यते? अत्र पुच्छं नाम प्रतिष्ठा कारणत्वम् उच्यते। तर्हि कारणं हि कार्याणां प्रतिष्ठा। अर्थात् प्रतिष्ठा इत्युक्ते आधारः। आधारः अथवा प्रतिष्ठा कस्य किं भवति? उदाहरणार्थं घटः इति कार्यं। घटस्य प्रतिष्ठा का इति चेत् मृत्तिका इति वक्तव्यं। कुतः? घटस्य आधारः मृत्तिका एव। घटस्य आधारस्तु उत्पीठिका इत्यादयः भवन्ति खलु इति चेत् तथा न। तत्र तादात्म्यसम्बन्धेन तत्र मृत्तिका एव घटस्य आधारः भवति। मृदवयवेष्वेव घटः वर्तते इति कृत्वा तत्र कार्याणां कारणमेव प्रतिष्ठा भवति। प्रतिष्ठा नाम केवलम् इदानीं स्थितिकाले प्रतिष्ठा इति न, अपि तु त्रिष्वपि कालेषु आधारत्वम् उच्यते। उत्पीठिकादयः स्थितिकाले कदाचित् आधाराणि स्युः, किन्तु अत्र तु त्रिषु कालेषु उच्यते। उदाहरणार्थं कार्यम् उत्पत्तेः प्रागपि कारणे भवति, नाशानन्तरमपि कारणेव लीयते। तर्हि उत्पत्तेः प्राक् सृष्ट्यनन्तरं नाम स्थितिसमये, अनन्तरं नाशानन्तरञ्च कारणं यत्र लीनतां गच्छति, यत्र आश्रयं प्राप्नोति, तदेव वस्तुतः तस्य कार्यस्य प्रतिष्ठा भवति। अतः कारणत्वस्य ज्ञानेन तस्य प्रतिष्ठात्वमपि ज्ञायते। अतः पुच्छशब्देन प्रतिष्ठा कारणत्वम् उच्यते। तादृशप्रतिष्ठाकारणत्वम् अस्य सम्भवति। कस्य? प्रथमजस्य सम्भवति। कुतः? यतः सर्वं प्रति तस्य कारणत्वात्। यथा वृक्षविरुधां पृथिवी। सम्यक् एकम् उदाहरणं, समीचीनम् एकम् उदाहरणं यच्छन्ति आचार्याः। कारणं कार्याणां प्रतिष्ठा इति कथं ज्ञातव्यम् इति चेत् वृक्षविरुधां पृथिवी। वृक्षसस्यानि यान्यपि वर्तन्ते, तानि सर्वाण्यपि पार्थिवानि सन्ति। तर्हि पार्थिव इत्युक्ते पृथिव्या उत्पन्नानां सर्वेषां कृते पृथिवी एव आधारोऽपि अस्ति। तद्वत् यद्यतः उत्पद्यते तत् तस्य आधारः इति व्याप्तिः वक्तुं शक्या। अतः इदानीं हिरण्यगर्भस्य एव कारणत्वं वर्तते सर्वेषां प्रति। तर्हि हिरण्यगर्भ एव आधारः इति प्रतिष्ठा। आधारो नाम प्रतिष्ठा कारणम्। सर्वबुद्धिविज्ञानानां च महत्तत्त्वं कारणम्। अत्र हिरण्यगर्भो नाम कः इति चेत्
तत्र महत्तत्त्वम् इति एकं तत्त्वं स्वीक्रियते साङ्ख्यैः। तस्य नाम महत्तत्त्वम् इति, नाम मूलप्रकृतितः। मूलप्रकृतिर्नाम साङ्ख्ये उच्यमाना त्रिगुणात्मिका या प्रकृतिः अथवा प्रधानं, तदेव अत्र मायाशब्देन कथ्यते वेदान्ते, अथवा वेदान्ते या माया इति शब्देन कथ्यते तदेव साङ्ख्यैः मूलप्रकृतिरिति कथ्यते। ततः महत्तत्त्वस्य उत्पत्तिः तैः अङ्गीक्रियते। अस्माकं मते तावत् महत्तत्त्वं नाम तत् हिरण्यगर्भः इत्युच्यते। यतः समष्टि एवं महद्यक्षं प्रथमजम् इति श्रुत्यन्तरात्। तथा च तत्र प्रथमजत्वम् इत्यत्र प्रणत्वादेव कारणस्य प्रतिष्ठात्वम् अपि वर्तते। तथा च इदानीं महत्तत्त्वं नाम हिरण्यगर्भः, हिरण्यगर्भस्य प्रथमजत्वम् अतएव कारणत्वं, यत् कारणं तदेव प्रतिष्ठा भवति। किञ्च सर्वबुद्धिविज्ञानानां च महत्तत्त्वं कारणम्। अस्माकं व्यष्टिविज्ञानं यद्भवति तत्प्रति समष्टिविज्ञानं कारणम्। तेन तद्विज्ञानमयस्य आत्मनः प्रतिष्ठा, इत्युक्ते तद्विज्ञानमयस्य आत्मनः प्रतिष्ठा, कारणत्वेन प्रतिष्ठात्वं सिद्ध्यति तस्य विज्ञानमयस्य इत्यर्थः। तदप्येष श्लोको भवति पूर्ववत्, अस्मिन् विषये अयं श्लोकः भवति इति विज्ञानमयस्य शिर आदि कल्पना कृता। यथा अन्नमयादीनां ब्राह्मणोक्तानां प्रकाशकाः श्लोकाः एवं विज्ञानमयस्यापि। एते श्लोकाः अन्नमयस्य क्षम्यतां विज्ञानमयस्य प्रकाशकाः मन्त्राः वर्तन्ते इति पूर्ववत् व्याख्यानं कर्तव्यम्। तत्र हिरण्यगर्भस्य प्रथमजत्वे इतोपि तत्र प्रमाणं प्रदर्श्यते। आदिकर्ता स भूतानां ब्रह्माग्रे समवर्तत, हिरण्यगर्भः समवर्तताग्रे, भूतस्य जातः पतिरेक आसीत् इत्यादि मन्त्राः तत्र प्रमाणभूताः वर्तन्ते इति एवं रूपेण चतुर्थः अनुवाकः समाप्तः। अधुना पञ्चमः अनुवाकः आरभ्यते। विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते। विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति। शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति। तस्यैषैव शारीरात्मा इति अग्रे अस्ति। इदानीं पञ्चमः अनुवाकः। विज्ञानं यज्ञं तनुते कर्माणि तनुते अपि च विज्ञानं देवाः सर्वे ब्रह्म ज्येष्ठम् उपासते। विज्ञानं ब्रह्म चेत् वेद तस्मात् न प्रमाद्यति चेत् तस्माच्चेन्न प्रमाद्यति। शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति मन्त्रः। विज्ञानं यज्ञं तनुते नाम विज्ञानं नाम कः अर्थः प्रतिपादितः पूर्वं। विज्ञानं नाम वेदार्थविषयकः निश्चयः इत्युक्तम्। अतः तस्य इदानीं विज्ञानं यज्ञं तनुते इत्युच्यते। विज्ञानं यज्ञं तनुते इत्यस्य अर्थः यज्ञादीनाम् अनुष्ठानार्थं विज्ञानं कारणं। तनुविस्तारे इति धातुः अनुष्ठानमिति अर्थः अस्माभिः स्वीकृतः। विज्ञानं यज्ञं तनुते इत्यस्य अर्थः विज्ञानमेव यज्ञादिकं कुरुते। कुरुते नाम अर्थः पूर्वं तु उक्तं निश्चयात्मकं ज्ञानं तत् वेदार्थविषयकं निश्चयात्मकं ज्ञानमिति। तर्हि निश्चयः यदि बुद्धिरूपः तर्हि तस्य कर्तृत्वं कथम् इति पृच्छते। तदानीम् अग्रे उच्यते विज्ञानवान् हि यज्ञं तनोति श्रद्धादिपूर्वकम्। तर्हि विज्ञानं यज्ञं तनुते इति वाक्ये वर्तते। विज्ञानं यज्ञं तनुते इत्यस्य विज्ञानमेव कर्म करोति इति जातम्। एतादृशकर्मकर्तृत्वरूप कारणत्वं कर्तृत्वं तस्य कथम् इति चेत् तदानीम् उच्यते वस्तुतः कर्तृत्वम् औपचारिकम् अत्र। कुतः विज्ञानवान् हि यज्ञं तनुते इत्यर्थः। विज्ञानं यज्ञं तनुते नाम बुद्धिरेव करोति इति न। यस्य तादृशी बुद्धिर्वर्तते सः करोति, तस्य कर्तृत्वं जीवस्य। अतः विज्ञानवान् इत्यर्थः। विज्ञानवान् हि यज्ञं तनोति। कथं तनोति? श्रद्धादिपूर्वकं। पूर्वमुक्तं यज्ञादिकम् अनुष्ठातुं श्रद्धा अपेक्षिता भवति, तस्यैव अधिकारः इति। अतः तादृशश्रद्धादिपूर्वकं किञ्च यस्य यज्ञादिविषयकज्ञानं वर्तते तादृशेन कर्त्रा यज्ञादिकम् अनुष्ठीयते। अतः विज्ञानं यज्ञं करोति इत्युक्ते अर्थः श्रद्धादिपुरस्सरं विज्ञानं
यज्ञं कर्तुं प्रेरयति तथा च विज्ञानवान् यज्ञं करोति इत्यर्थः अतः औपचारिकं तत् कर्तृत्वम् अतः विज्ञानस्य कर्तृत्वं तनुते इति अतः विज्ञानस्य कर्तृत्वं यज्ञं तनुते कर्तृत्वं तनुते इति कर्तृत्वम् औपचारिकम् न केवलं यज्ञादिकं तनुते अपि तु कर्माणि च तनुते विज्ञानं यज्ञं तनुते कर्माणि तनुते अपि च अर्थः न केवलं यज्ञं तनुते किन्तु नाम यज्ञादि अनुष्ठानार्थं केवलं कारणत्वमस्ति इति न कर्माणि प्रत्यपि कारणत्वमस्ति कथं कर्माणि च तनुते इत्युच्यते कर्माणि च तनुते इत्युक्ते तत्र लौकिकानि कर्माणि इत्यर्थः पूर्वं वैदिकानि कर्माणि उक्तानि यज्ञम् इत्युक्ते वैदिकं कर्म अत्र इदानीं कर्मशब्देन लौकिकं कर्म तर्हि लौकिकानि वैदिककर्मणां च अत्र सङ्ग्रहः कृतः विज्ञानं यज्ञं तनुते इत्यत्र वैदिककर्म कर्माणि तनुते अपि च इत्यत्र लौकिकम् इत्यर्थः तथा च विज्ञानमयस्य तत्र औपचारिककर्तृत्वमपि पूर्वं प्रदर्शितं तथा च कर्माणि च तनुते लौकिककर्माण्यपि तेन अनुष्ठीयते इत्युक्ते तादृशविज्ञानवता पुरुषेण अनुष्ठीयते इत्यर्थः अनन्तरं यस्मात् तत्र विज्ञानकर्तृकं सर्वं तस्माद् युक्तं विज्ञानमयः आत्मा इति विज्ञानं तत्र सर्वं करोति इत्युच्यते यज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च इत्युक्तं तर्हि सर्वविधकर्म प्रति विज्ञानस्य कथं कारणत्वम् इति चेत् वस्तुतः अपरब्रह्म यद्वर्तते ईश्वर इति शब्देन विधीयते सः ईश्वर एव सर्वं प्रति कारणीभूतः किन्तु विज्ञानं तु अदृष्टद्वारा कारणम् अतः तत्र कारणत्वमपि गौणमेव वस्तुतः अपरब्रह्मणः एव साक्षात् तत्र कारणत्वं वर्तते अनन्तरं कर्माणि तनुतेऽपि च इत्युक्तं यस्माद् विज्ञानकर्तृकं सर्वं तस्माद् युक्तं विज्ञानमयः आत्मा ब्रह्मेति इदानीं किं विज्ञानमयस्य शिरःपाण्यादिकवत्वं सर्वम् उक्त्वा एतादृशविज्ञानमयः ब्रह्म वर्तते इति चिन्तनीयम् इति उपासना उच्यते तथा च कुतः ब्रह्म तद्भवति यतः विज्ञानकर्तृकं सर्वं विज्ञानकर्तृकमस्ति निश्चयपूर्वकमेव सर्वोऽपि कर्ता करोति एवं खलु अतः जानाति इच्छति यतते इति क्रमः जानाति इत्युक्ते निश्चिनोति इत्यर्थः निश्चयपूर्वकमेव तस्य कार्यं सम्भवति अतः सर्वविधकर्म प्रति तादृशस्य कर्तुः निश्चयः अपेक्षितः भवति अतः विज्ञानकर्तृकमेव सर्वं तस्माद् युक्तं विज्ञानमय आत्मा ब्रह्मेति तर्हि ब्रह्मैव सर्वम् एतस्यापि तथैव विज्ञानकर्तृकत्वमेव सर्वस्यापि इति कृत्वा तादृशब्रह्मत्वचिन्तनं विज्ञानमये कर्तव्यम् अर्थात् उपासनीयम् इत्यर्थः अनन्तरं तथा च विज्ञानं यज्ञं तनुते इति वाक्योक्तं सर्वकर्मकर्तृत्वं विज्ञानमयकोशे इत्यर्थः विज्ञानमयकोशे जगत्कारणत्व साम्यसम्पादनद्वारा अपरब्रह्मारोपे निमित्तम् इत्यर्थः अर्थात् यत्किञ्चित् उपासनमुच्यते तत्र उपास्यस्य किं भवति तत्र आरोपः कस्यचन उपास्यस्य भवति कुत्रचित् इदानीम् उदाहरणार्थं शालग्रामे विष्णोः उपासना कर्तव्या इत्युक्ते शालग्रामः इति तत्र आरोप्यविषयः भवति तत्र आरोप्यते किम् आरोप्यते विष्णुत्वम् आरोप्यते विष्णुत्वबुद्धिरारोप्यते अनन्तरम् एतादृशस्थलेषु बहुत्र तत्र उपासनं यत्र यत्र विधीयते तत्र यस्य उपरि यादृशबुद्धिः कर्तव्या वर्तते तयोः किञ्चित् सादृश्यम् उच्यते कुत्रचित् सादृश्यं न भवति बहुत्र सादृश्यं भवति यथा मनो विश्वे देवाः मनसि च विश्वे देवानाम् उपासना दृष्टिः कर्तव्या इत्युक्ते अनन्तं वै मनः अनन्तं विश्वे देवाः अतः अनन्तमेव सः लोकं जयति इत्यादि वाक्यं वर्तते तर्हि एवं रूपेण मनसि विश्वे देवानाम् उपासना यत्र विधीयते तत्र मनः आधारः अस्ति तत्र उपास्यधर्माः ये भवन्ति विश्वे देवाः उपासनीयाः सन्ति किमर्थं नाम किं सादृश्यमस्ति अनयोः यदि सादृश्यबुद्धिर्नास्ति तदानीं तत्र मनसः स्थापनं कर्तुं न शक्यते अतः उपासनासु प्रायः
एतादृशसादृश्यं प्रतिपाद्यते। किं तत् सादृश्यम्? अनन्तत्वम् इति सादृश्यम्। कथं? विश्वे देवाः अनन्ताः वर्तन्ते। अनन्तानाम् असङ्ख्याकाः सन्ति, बहवः सन्ति इत्यर्थः। अनन्तरं मनस्यपि वृत्तयः अनन्ताः वर्तन्ते। तर्हि इदानीं किं जातम्? उपास्यः भवति उपास्याः भवन्ति विश्वे देवाः, तेषाम् आरोपः कुत्र कर्तव्यः? मनसि। तर्हि मनस्यपि तादृश आनन्त्यं वर्तते। किं निमित्तकम् आनन्त्यमस्ति मनसि? वृत्तिनिमित्तकम् आनन्त्यमस्ति। मनसि कति वृत्तयः सन्ति इति वक्तुं न शक्यते। प्रतिक्षणमपि अनेकाः वृत्तयः उत्पद्यमानाः एव भवन्ति। तर्हि मनसः एवं रूपेण वृत्त्यपेक्षित नाम वृत्तिसापेक्षानन्त्यं वर्तते। अतः मनस्यपि आनन्त्यमस्ति, विश्वे देवेष्वपि आनन्त्यं वर्तते। एतादृश आनन्त्यमिति सादृश्यं स्वीकृत्य अत्र उपासना विधीयते। तद्वदेव अत्रापि विज्ञानमये ब्रह्मदृष्टिः कर्तव्या इत्युक्ते किमपि सादृश्यं स्यात् खलु इति प्रश्नः। तादृशसादृश्यम् अत्र उच्यते इत्यर्थः। किं सादृश्यमत्र? ब्रह्मणः जगत्कारणत्वमस्ति, विज्ञानमयस्यापि जगत्कारणत्वं वर्तते। कथं जगत्कारणत्वम् इति चेत् यथा तत्र पूर्वमुक्तम् अदृष्टद्वारा इति। विज्ञानमयः अदृष्टद्वारा कारणम्, अपरब्रह्म तु साक्षादेव ईश्वरत्वात् कारणम्। तर्हि जगत्कारणत्वमिति किञ्चित् साम्यम् अस्ति। अतः अत्र विज्ञानमये ब्रह्मत्वबुद्धिः कर्तव्या इत्याशयः। अतः तत्र उच्यते यस्माद्विज्ञानकर्तृकं सर्वं, तदेव अत्र साम्यमुच्यते। उपास्यस्य ब्रह्मणः सादृश्यम् अत्र स्यात्। तत् कीदृशसादृश्यं? सर्वं प्रति कारणत्वम्, अखिलकारणत्वम्। तदेव उच्यते यस्माद्विज्ञानकर्तृकं सर्वं तस्माद्युक्तं विज्ञानमयस्य आत्मा ब्रह्म इति उपासनम्। तद्युक्तमित्यर्थः, उपासनं युक्तं। किञ्च विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति इति वाक्यमस्ति अग्रे। विज्ञानं ब्रह्म, सर्वे देवाः इन्द्रादयः ज्येष्ठं प्रथमजत्वात् सर्वप्रवृत्तीनां वा तत्पूर्वकत्वात् प्रथमजं विज्ञानं ब्रह्म उपासते ध्यायन्ति, तस्मिन् विज्ञानमये ब्रह्मणि अभिमानं कृत्वा उपासते इत्यर्थः। तत्र विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठम् उपासते इति अग्रिमवाक्यम्। विज्ञानं देवाः सर्वे, देवाः सर्वेपि विज्ञानं ब्रह्म ज्येष्ठम् इति उपासते। उपासते इत्युक्ते उपास्ते, उपासाते, उपासते, उपासनं कुर्वन्ति इति बहुवचनं। विज्ञानं ब्रह्म, सर्वे देवाः इन्द्रादयः, सर्वे देवाः के? इन्द्रादयः देवाः सर्वे। ज्येष्ठं प्रथमजत्वात् सर्वप्रवृत्तीनां वा तत्पूर्वकत्वात् प्रथमजं विज्ञानं ब्रह्म उपासते। अत्र विज्ञानमेव ब्रह्म इति उपासनं कुर्वन्ति देवाः। कुतः? ज्येष्ठं तत् प्रथमजं हिरण्यगर्भ इत्युक्तं। तर्हि प्रथमजत्वात् तादृशप्रथमजत्वसाम्यात् सर्वप्रवृत्तीनां वा, अत्रापि साम्यमस्ति। किं साम्यमस्ति? वस्तुतः विज्ञानमयः नाम हिरण्यगर्भ इत्युक्तं। हिरण्यगर्भस्य प्रथमजत्वं वर्तते। एवमेव अत्रापि विज्ञानमयः यः वर्तते, निश्चयात्मक विज्ञानमयः, तस्यापि सर्वप्रवृत्तीनां प्रति कारणत्वमपि अस्ति, प्राथम्यमपि अस्ति। यतः निश्चये कृते सत्येव कार्ये प्रवर्तते, अतः कार्यं प्रति निश्चयः कारणम्। अतः विज्ञानमयस्य सर्वकार्यं प्रति निश्चयात्मकरूपेण प्राथम्यं वर्तते, तदेव तस्य कारणत्वम् इति कृत्वा तस्य प्राथम्यं ज्येष्ठत्वम्। अतः सर्वे देवाः विज्ञानमये ज्येष्ठत्वबुद्धिं स्थापयन्ति। तथा च ज्येष्ठं प्रथमजत्वात् सर्वप्रवृत्तीनां वा तत्पूर्वकत्वात् प्रथमजं विज्ञानं ब्रह्म उपासते। उपासते नाम ध्यायन्ति इत्यर्थः। ध्यायन्ति नाम देवाः इदानीं ध्यानं कुर्वन्ति वा इति चेत् तथा न। पूर्वस्मिन् जन्मनि ध्यात्वा ते आगताः, अत एव इदानीं ते देवाः सम्भूताः। अर्थात् ते पूर्वजन्मनि देवाः एवं रूपेण बुद्धौ हिरण्यगर्भस्य ध्यानं कृत्वा अथवा तत्र प्रथमजस्य ध्यानं कृत्वा ज्येष्ठम् इति ध्यानं कृत्वा ते समागताः सन्ति। अतः ध्यायन्ति इत्यनेन ते ध्यानं कृतवन्तः इत्यर्थः। देवाः सर्वे स्वपूर्वजन्मनि तथा
यजमानावस्थायां ध्यानं कृतवन्तः पूर्वजन्मनि कर्म अनुष्ठितं तैः पूर्वजन्मनि अनुष्ठितकर्मणां फलरूपेणैव ते इदानीं स्वर्गादिकं प्राप्तवन्तः कुतः स्वर्गादयः कथं प्राप्यन्ते कर्मभिः प्राप्यन्ते यथा ज्योतिष्टोमे स्वर्गकामो यजेत इति वाक्यम् अस्ति तादृशयागादीनाम् अनुष्ठानेन ते इदानीं देवशरीरं प्राप्तवन्तः तदानीं यदा ते कर्मणाम् अनुष्ठानं कृतवन्तः तदानीम् उपासनामपि कृतवन्तः तत्सन्दर्भे यजमानरूपेण तैः तत्र विज्ञानमये ज्येष्ठत्व उपासनं कृतमस्ति इत्यर्थः तस्मिन् विज्ञानमये ब्रह्मणि अभिमानं कृत्वा उपासते इत्यर्थः तर्हि ज्येष्ठत्वाभिमानं प्राप्य ब्रह्मणि कृत्वा उपासते इत्युक्ते विज्ञानमये ब्रह्मणः तादात्म्यम् आरोप्य उपासनं कृतवन्तः इत्यर्थः उपासते इत्युक्ते यद्यपि वर्तमानकाले वर्तते किन्तु तत् कृतवन्तः इति स्वीकर्तव्यम् तस्मात् ते महतः ब्रह्मणः उपासनात् ज्ञानैश्वर्यवन्तो भवन्ति भवन्ति इत्युक्ते अतएव तेषां ज्ञानैश्वर्यशक्तिमत्वम् इदानीं वर्तते इत्यर्थः तस्मात् ते महतः ब्रह्मणः उपासनात् महतः ब्रह्मणः इत्यस्य का आशयः महत्तत्त्वरूपब्रह्मण महत्तत्त्वम् इति तस्य नाम महत्तत्त्वं समष्टि बुद्धितत्त्वमिति यत् साङ्ख्ये उच्यते तदेव अस्माकं मते समष्टि सूक्ष्मशरीराभिमानी इत्युच्यते तदेव हिरण्यगर्भ इति नाम अत्र महतो ब्रह्मणः इत्युक्तं तथा च तस्मात् ते महतः ब्रह्मणः उपासना तादृशमहतः ब्रह्मणः हिरण्यगर्भरूपस्य ब्रह्मणः उपासनां कृतवन्तः अतैव ज्ञानैश्वर्यवन्तो भवन्ति अतैव तादृश हिरण्यगर्भस्य उपासनाया एव तेषाम् इदानीम् ऐश्वर्यं वर्तते ऐश्वर्यस्य समग्रस्य भग इतीर्यते इति एकत्र सङ्ग्रहः अस्ति तथा च भगवान् इत्युक्ते एतादृश ऐश्वर्यवान् इत्यर्थः ऐश्वर्यं च देवानां भवति अतः ऐश्वर्यं कथं समापन्नमिति चेत् पूर्वजन्मनि कृत उपासनद्वारा एव अतः उपासनात् ज्ञानैश्वर्यवन्तो भवन्ति उपासनात् ज्ञान ऐश्वर्यवन्तो भवन्ति तच्च विज्ञानं ब्रह्म चेद्यदि वेद विजानाति न केवलं वेदैव तस्मात् ब्रह्मणश्चेन्न प्रमाद्यति बाह्येष्वेव स्वात्मभावितत्वात् प्राप्तं विज्ञानमये ब्रह्मणि आत्मभावनायाः प्रमदनं तन्निवृत्त्यर्थमुच्यते तस्माच्चेन्न प्रमाद्यति इति इतः अग्रिमकक्षायां पश्यामः तथा च अत्र पञ्चमः अनुवाकः आरब्धः विज्ञानं विज्ञन्तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते इति पर्यन्तं जातमस्ति अतः अग्रे अनन्तरं पश्यामः संशयाः सन्ति चेत् पृच्छन्तु नो चेत् समापयामः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 धन्यवादः स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।